रुद्राभिषेकस्तोत्रं महाभारतान्तर्गतम्। कृष्णार्जुनावोचतुः। ॐ नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखग्नाय नमोऽस्त्वन्धकघातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेधसे पिनाकिने हविष्याय सत्याय विभवे सदा विलोहिताय धूम्राय व्याघायानपराजिते नित्यं नीलशिखण्डाय शूलिने दिव्यचक्षुषे होत्रे पौत्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिका भर्त्रे सर्वदेवस्तुताय च वृषध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्यमानाय सलिले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृ।